सर्वत्रानादरं कुरु स्वप्नेन्द्रजालवत्पश्य पश्यदिना नेत्रीणि पञ्च वा मित्रक्षेत्रधनागारदारदायादिसम्पदः यत्र यत्र भवे तृष्णा संसारं विद्धि तत्र वै प्रौढ वैराग्यमाश्रित्य वीत तृष्ण सुखी भवान तृष्णा भवा। मात्र आत्मको बन्धस्तन्नाशो मोक्ष उच्यते भवा संस ते मात्रेण प्राप्त तुष्टिर तो मुहुर्मुहुः त्वमेकश्चेतनशुद्धो जडं विश्वमतस्तथा अविद्यापि न किञ्चित्सा कापभुत्सा तथापिते सुता कला णि शरीराणि सुखानि च संसक्तस्यापि नष्टानि तव जन्मनि जन्मनि अलमर्थेन कामेन सुकृतेनापि कर्मणा एभ्यः संसारकान्तारेण विश्रान्तमभून्मनः कृतं न कति जन्मानिकाये न मनसा गिरा दुःखमाय सदं कर्म तद्याप्युपरम्यताम् नमस्ते शारदे देवि काश्मीरपुरवासिनि त्वामहं प्रार्थये नित्यं विद्यादानञ्च च देहि मे नमस्कारः